ధవళ వుషమిండోర్ మండలె సన్నిష్టం భుజగ వలయహారం భస్మ దిగ్ధాంగీశం మృగయ పరశు పాణి చారుౌళి హృదయ కమల మధ్యే సంతతయామి శివో మహేశ్వర శంభు పినాకీ శశిశేఖర వామదేవో విరూపాక్ష కపర్దీ నీలలో शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपि विष्णोऽम्बिकानाथश्रीकण्ठो भक्तवत्सलः भवः शर्वस्त्रिलोके शशिति उग्रकपाली कामारी अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षकालकालः कृपानिधिः भीमः परसुहस्ताश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूडोभस्मोद्धूलितविग्रहः सामप्रियः सर्वमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्यग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथप्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो गिरीशोनगः भुजङ्गभूषणो भग्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारातिर्भगवान्प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनजनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्रहिर्भूज्ञो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः कण्डपरशुः अजः मृढः पशुपतिर्देवो महादेवो व्ययो हरिः फोषदन्तभिदव्यग्रो दक्षाध्वरहरोहरः भगनेत्रभिदव्यक्तः सहस्राक्षःसहस्रपात् अपवर्गप्रदो सन्तः तारकपरमेश्वरः एवम् श्री शम्भुदेवस्य शतम् श्रीशिवाश्चोत्तरशतनामस्तोत्रम् समाप्तम्